सर्वदक्षोमणहराय हं वट्ब्रह्मणे परं ज्योतिषे ओं ब्रह्महत्रारहं वट्
अस्तोकं प्रस्तुवाना प्रतिपण जलधौ पाटवं पाडवस्य श्रेयो वत्संविधत्तां स्थितदुरितः श्रीधरास्त्रस्य नाभिः ॐ ब्रह्महस्तारं वक्ष्वाः चूडालकालानलचलनसमानं परासां परायं यासावासाद्यमाद्यत्सुरभटसुभुज स्फोटकोलाहलाढ्यं दैत्यारण्यं दहन्ती विरचयति यशो भूतिशुभ्रा धरित्रीं सावश्चक्रश्च नक्रश्च दमृदितगजत्रायिणी नाभिरव्या ॐ ब्रह्महस्तारं वक्ष्वाः सान्ध्यमत्यर्विदलितवपुषः प्रत्यनीकस्य रक्तैः स्पायं नक्षत्रराजन्ति दिशि कणकः कीकसैकीर्यमाणैः नाकौ गप्पक्ष्मलाक्षी नवमदहसितच्छायया चन्द्रपादान् राधाङ्गी विस्तृणानां रचयतु कुशलं पिण्डिकायामुदीवः ॐ ब्रह्महस्तारं वक्ष्वाः श्रीमं निःसृताय भुजधरणिधरा घाटतक्कैडभारेः आशाकूलङ्कषद्धे रहितबलमहाम्भोधिमासादयन्त्या चक्रज्वालापगायाश्चलधरलहरि मालिका तन्तुरायाः विभ्रत्या वर्तभावं भ्रमयतु भुवने पिण्डिकावः प्रशस्तिम् ॐ ब्रह्महस्तारं वक्ष्वाः कृत्वाहवाग्रे प्रतिभटविजयोपार्जितां वीरलक्ष्मीम् आनीतायास्ततोऽस्यास्मसविधमसुरत्वेषिणा पूरुषेण प्रासादं वासहेतोः विरचितमरुणैरस्त्रिभिः सूचयन्ती नाभिर्भो निर्मिमीतां रथचरणपतेः निर्वृतिं निर्विघाता ॐ ब्रह्महस्तारं वक्ष्वाः वीरा पाण्डुगण्डैररिवतिमुखैः पिण्डिकाकृष्णहेतेः उच्छण्डासु प्रवर्षैर्महसतिलकैः वृत्तसौन्दीर्यचर्या वित्रग्रामाधिपत्यद्रुहिणवदमशीदूषिताक्ष क्षमाभृत् सेवाहेवाकपाकं शमयतु भवतां कर्म शर्म प्रतीपम् ॐ ब्रह्महस्तारं वक्ष्वाः उन्नतिं या प्रथयति कमलं याति रोभाव्यभाति स्रष्टस्रष्टेर्दवीयः कुवलयमहितं या विभक्ति स्वरूपं भूम्ना स्वेनान्तरिक्षं कवलयति च या सा विचित्रा विधत्तां दैतेयारातिनाभिद्रविणप्रतिपद द्रोहिणीं सम्पदं वः ॐ ब्रह्महस्तारं वक्ष्वाः वाणी वाङ्गैश्चतुर्भिः सदसि सुमनसां द्योतमानस्वरूपा बाह्वन्तस्तामुरारेः अभिमतमखिलं श्रीरिव स्पर्शयन्ती दुर्गे वोग्राकृतिरिया त्रिभुवनजननस्तेव संहारधुर्या मर्यादालङ्घनं वक्षपयतु महती हेतिवर्यस्य नाभिः ॐ ब्रह्महस्तारं वक्ष्वाः सस्यन्दसन्दोहनीभिः पाटीरैः प्रौढचन्द्रादपतय सुषुमा लोपनैर्लेपनैश्च धूपैः कालागरुडापि सुरसुषो विस्रवत्यासु यस्य गन्धं रुन्धन्ति सावस्तिरमसुरभिदो नाभिरव्यानभव्या ॐ ब्रह्महस्तारं वक्ष्वाः साक्षिणी साक्षिणी महा ॐ ह्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय वराय परमपुरुषाय परमात्मने परकर्ममन्त्रयन्त्रतन्त्र औषधत्रयत्राणि शम्बरसंहर मृत्योर्मोदयमोचय ॐ नमो भगवते महादर्शनाय दीप्ते कालावर्यजाय सर्वदिक्षोमणहराय हं वट् ब्रह्मणे परं ज्योतिषे ॐ ब्रह्महस्तारं वट् स्वाहा
वेधमानां धनाय ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय वराय परमपुरुषाय परमात्मने परकर्म मन्त्र यन्त्र तन्त्र औषधात्र यज्ञानि संहर मृत्योर्मोदय मोदय ॐ नमः भगवते महासुदर्शनाय दीप्ते ज्वालावर्यदाय सर्वदिक्षोपणहराजं वत्ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महत्रारं वट्वायन्द्रामजस्तं श्रुतिपथकटुकं देवनक्रीडनेषु स्वर्वैरिस्वैरवत्यो भयविवसधियः कातरन्यस्तचाराः मन्दाक्षं यान्त्यमन्दं प्रतियुवतिमुखैर्दर्शितोत्प्रासदर्पैः स्तादस्त्राधीशितुर्वः तव कितयशसे द्वेषिणां क्रोशनाय ॐ श्रीं ह्रीं क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय वराय परमपुरुषाय परमात्मने परकर्म मन्त्र यन्त्र तन्त्र औषध अस्त्र यत्राणि संहर मृत्योर्मोदय मोचय ॐ नमो भगवते महासुदर्शनाय दीप्ते ज्वालावर्युताय सर्वदिक्षोपणहराय हुं फट् ब्रह्मणे वरं ज्योतिषे ॐ ब्रह्महत्रारहं वट्वास्कन्दं विशीर्णं प्रसवपरिकरं भक्तपत्रोपमर्धं सम्यग्वर्षासु दर्शातुरघकपरिषत्पीतरक्तोदकासु अक्षं रक्षस्तरूणाम् अशनिवदशनैः प्रापतन्मूर्ध्निमूर्ध्नि स्तादस्त्राधीशितुर्वः तव कितयशसे द्वेषिणां क्लोशनाय ॐ ब्रह्महत्रारहं वट्वाः ईशां सङ्ग्रामसत्त्वे महविक्तपतो दीप्तिभिः संहताभिः जिह्वाडे सप्तभिक्वे धनुजकुलः विद्युत्पतो नेमिजुह्वा वैकुण्ठास्त्रस्य कुण्डं महदिव विलसत्पिण्डिका वेदि मध्ये दिस्याद्दिव्यद्धिदेस्यं मनमिह भवताम् अक्षतोन्मेषमक्षम् ॐ ब्रह्महत्रारहं वट्वाः सुदर्शनाय इदम् शृङ्गाद्दोरद्रिशृङ्गातनुजविजयिनस्पष्टदानोद्यमानां शत्रुस्तम्भे रमाणां शिरसि निपतितः स्रस्तमुक्तास्ति पुण्ये रक्तैरभ्यक्तमूर्तेर्विदलनगलितैर्व्यक्तलीलायितद्धेः हर्यक्षस्यादिभङ्गं जलयतु जगता ईडितं क्रीडितं वः ॐ ब्रह्महत्रारहं वट्वाः नीलपद्मरागं कटकमिवधृतं बाहुनायन्मुरारेः दीप्तां रश्मीं दधानं नयनमिव यदुत्तारकं विष्टपस्य चक्रे चार्कस्य यद्वा परिधिरमिददैत्यहत्यामिवद्रात् अक्षं पक्षे पतित्वा परिघटयतु वः तद्धरिष्टां प्रतिष्ठाम् ॐ ब्रह्महत्रारहं वट्वाः अक्षं चक्रस्य धत्तामघगतशमनं
अन्तस्वच्छन्दमग्नोत्थितभृतलयं क्षत्रियाणां हतानाम् आरब्धं सोणितौघैः सरैव भवतु दिव्यहेत्यक्षमं या ॐ रक्तहत्कारं वत्साः भक्तानामिन्द्रियाणां कृतविजयमहाकाननक्रीडनानां सृष्टं चक्रे स्वरेण ग्रहणधिरणय वारिवद्वारणानां गम्भीरं यन्त्रकर्तं कमपि कृतधियो मन्वते यत्प्रदेयात् अस्थूलां संविदं अस्त्रिजगदभिमतस्थूललक्षं तदक्षम् ॐ ब्रह्मसहस्रारं वत्साः प्राणादीन् सन्नियम्य प्रणहितमनसां योगिनामन्तरङ्गे तुङ्गं सङ्कोच्य रूपं विरचितग्रहणाकाश रुच्छ्रासिकेन प्राप्तं यत्पूरुषेण त्वमहिमसदृशं धामकामप्रदं वः भूयात् तद्भूर्भुवस्वस्त्रयवरिवसितं पुष्कराक्षायुधाक्षम् ॐ ब्रह्मसहस्रारं वत्साः वेद्रेण धाम्ना चरणनकभुवा बद्धवासस्य मध्ये चक्राध्यक्षस्य बिभ्रत्परिहसितजप पुष्पकोशान् प्रकाशान् शुभ्रैरभ्रैरदभ्रैः सरदिततयितो व्योमविभ्राजमानं प्रातस्त्यादित्यरोचिस्ततमिव भवतः पातुराधाङ्गमक्षम् ॐ ब्रह्मसहस्रारं वत्साः अक्षमध्यक्षतां वः ॐ ब्रह्मसहस्रारं वत्साः षट्पक्षेण रक्षक्षतममरगणं लक्ष्यवैलक्ष्यमाणौ लक्ष्मीमक्षीयमाणां वरमधरभुजे वज्रशिक्षानपेक्षे निक्षिप्य क्षिप्रमध्यक्षयति जगति यद्दक्षतां दिव्यहेतेः अक्षमामक्षमां तक्षपयतु भवताम् अक्षजिल्लक्ष्यमक्षम् ॐ श्रीं ह्रीं क्लीं कृष्णाय
देवीं मानुषीं च क्षिपरुसरिपदं दुस्तरावस्त्रराजः ॐ ब्रह्महत्रारहं वट् स्वाहा भस्तारालकाले रुचिरतलचया श्यामलैः शस्त्रजालैः ज्वालाभिः सप्रवालप्रकटितकुसुमो बद्धसङ्घैः स्फुलिङ्गैः प्राप्तानां पानमूलं प्रकृतिमधुरया छायया तापहृद्वः दत्तामुग्रोक्तकाण्डफलमभिरचितं विष्णुसङ्कल्पवृक्षः ॐ ब्रह्महत्रारहं वट् स्वाहा मयिनं मदानां विजयविपतिरस्थानिनां द्वादशानां मार्तण्डानां समूढं महैव बहुला रत्नभासां वर्धिम् अर्चिः सङ्घातमेकीकृतमिव सिखिनां पाडवाग्रेसराणां शङ्खन्ते यस्य रूपं स भवतु भवतां तेजसे चक्रराजः ॐ ब्रह्महत्रारहं वट् स्वाहा पश्याक्षमुद्यद्भ्रुकुटिसमकुटं कुण्डलिस्पष्टदंष्ट्रं चण्डास्त्रैर्बाहुदण्डैः लसदरलसमक्षौम लक्ष्योरुकाण्डं प्रत्यालीढस्तपादं प्रधयतु भवतां पालनं यज्ञमग्रे चक्रेशो कालकाले विकटाटोपलोपाय रूपम् ॐ ब्रह्महत्रारहं वट् स्वाहा कुन्तं कृपाणं परशुहृदवहौ अङ्कुशं दण्डशक्ति शङ्खं कोदण्डपाशौ हलकुशलकर वज्रशूलांश्चहेतीं दोर्भिः संव्यापसंज्ञैः दधलतुलबलस्तम्भितारातिदर्पैः व्यूहस्ते गोभिमानी नरकविजयिनो जृम्भतां सम्बलेवः ॐ ब्रह्महत्रारहं वट् स्वाहा केशेरिपोरप्यसृजिरथपथे संश्रितेर्युत्कटाक्षं चन्द्राधक्कारियन्ते वपुषि च दलने मण्डले च स्वराङ्कं हस्ते वक्त्रे च हेतिः तवकिदमसमं लोचने मोचने च स्तादस्तोकायधाम्ने सुरवरपरिषत् सेवितं दैवतं वः ॐ ब्रह्महत्रारहं वट् स्वाहा चित्राकारैः स्वचारैर्वितसकलजगज्जागरूकप्रतापः मन्त्रं तन्त्रानुरूपं मनसि कलयतो मानयन्नात्मगुह्यान् पञ्चाङ्गस्फूर्तिनिर्वर्तितरिपुविजयो धाम षण्णां गुणानां लक्ष्मीं राजासनस्थ वितरतु भवतां पूरुषश्चक्रवर्ती ॐ ब्रह्महत्रारहं वट् स्वाहा वृत्ताभ्रमाणान्यरविवरमुखश्चन्द्रचण्डद्युतीनि ज्वालाजालावलीढपुटदुडुपटलि पाण्डुदिङ्मण्डलानि चक्रान्ताक्रान्तचक्राचलचलितमहि चक्रवालात्तशेषाणि अस्त्रग्रामाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि ॐ ब्रह्महत्रारहं वट् स्वाहा त्यक्तात्मशीलं शृणिरनुकरुणि पट्टिसस्पष्टसादः शक्तिशालीनशक्तिकुलिशवकुशलं कुण्ठदारकुठारः दण्डश्चण्डत्वशून्यो भवति तनु धनुर्यत्पुरस्तात् समस्तात् ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणे शार्मणाय ॐ ब्रह्महत्रारहं वट् स्वाहा
मध्यं विश्वस्य दास्वान् प्रधयतु भवतो हेतिरिन्द्रानुगस्य ॐ रङ्गहत्रारं वट्स्वाहा ज्ञानन्दशून्ये गलतिगणपतौ व्याकुले बाहुले चण्डे चाकित्यकुण्ठे प्रमदपरिषदिप्राप्तवत्यां प्रमादम् उच्छिद्याजौ बलिष्ठं बलिजभुजवनं योदला वालिभिक्षोः भिक्षां तत्प्राणरूपां सभवदकुशलं कृष्णहेतिक्षिणोतु ॐ रङ्गहत्रारं वट्स्वाहा भक्तौघाभ्यक्तमुक्ता फललुलितरसद्वीचिवृद्धौ महाब्धौ सन्ध्यासम्बद्धतारा जलधर शबल काशनीकाशकान्तौ गम्भीरारम्भमम्भच्चरमसुरकुलं वेदविघ्नं विनिघ्नं निर्विघ्नं पप्रसूतान्यपगतविपदं सम्पदं चक्रराजः ॐ रङ्गहत्रारं वट्स्वाहा काशी विप्लोष चैत्यक्षपणधरणि गद्ध्वंस सूर्याभिधाना ग्राहभेदान्तमालित्रुडनमुखगध वस्तु सत्कीर्तिगाथा गीयन्ते किन्नरीभिः कनकगिरिगुहागेहिभिर्यदीयाः देयाद्दैतेयवैरी ससकलभुवन श्लाघनीयां श्रियं वः ॐ रङ्गहत्रारं वट्स्वाहा वर्णान् विभृण्वन् विरचितभुवनानुग्रहान् विग्रहाण्यः चक्रेष्वष्टासुरुष्टासुरवरतरुणी कण्ठकस्तूरिकेषु आतारादन्नमालावदिषु वसति यः पूरुषो वत्सवध्या यद्धैरुद्धूतसत्त्वै उपहितमवहिध्वान्त मध्वान्तवर्ती ॐ रङ्गहत्रारं वट्स्वाहा प्रभृतिभृतुभुजस्फूर्तिभिर्मूर्तिवेदैः कालाद्ये चक्रशक्ये प्रकटितविभव पञ्चकृत्यानुरूपम् अर्धानामर्धितानामहरहरखिलं निर्विलम्बैर्विलम्बैः कुर्वाणो भक्तवर्गं कुशलिनमवतारायुध ग्रामणीर्वः ॐ रङ्गहत्रारं वट्स्वाहा कोणैरन्नैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे श्रीवाणी पूर्विकाभिः ददति विकसितशक्तिभिः केशवादीं तारान्ते भूपुरादौ रथचरणगदाशार्ङ्गखड्गान्वितासे यन्त्रे तन्त्रोदिदेवः स्फुरतु कृतपदं लक्ष्मलक्ष्मीसखस्य ॐ रङ्गहत्रारं वट्स्वाहा ॐ रङ्गहत्रारं वट्स्वाहा चन्द्रधामापिरूक्षः ऋक्वच्छायोऽपि कृष्णा कृतिरनलमयोऽप्याश्रितप्राणकारी धारासारोऽपि दीप्तो दिनकररुचिराप्युल्लसत्तारकश्रीः चक्रे षश्चित्रभूमा विदरतु विमतत्रासनं शासनं वः ॐ रङ्गहत्रारं वट्स्वाहा क्रस्तवस्ते सह रहनकलां कालतेयं न कालः किं वो रक्षांसि रक्षा तव फलतिपते यादसां पादसेवा वायो मृत्योऽसि भर्तुः त्यजधरधवनं सेव्यतां त्र्यम्बकेति राहुर्यत्यन्त्रपाला सदनुजविजयी हन्तु तन्त्राणुतां वः ॐ रङ्गहत्रारं वट्स्वाहा चक्रे प्रथमनुसका स्मेरपत्रारविन्दे बिम्बं वह्ने स्त्रिकोणं कहटिजयतया व्यष्टशक्तौ निषण्णा शोकं घोषोकमूले परसविदरसद्भीम भीमाक्ष भीमा पुंसो दिव्यास्त्रधामा
वक्त्रभागे